जय भीम दिनविशेष भीमसूर्याचा नऊ ऑगस्ट एकोणीसशे छप्पन डॉक्टर बाबासाहेब यांनी राजगृह मुंबई येथे मास्टर कृष्णराव फुलप्रिकर यांच्या आवाजात केले पाहूया आपण हाच तो ओरिजिनल आवाज जय भीम नमो सम्मासम्बुधस नमो तस भगवतो वरहतु सम्मासम्बुधस शिलानि पाणाति पाता वेरमणि शिखा पदं समारयामि पाणाति पाता णि शिखा पदम् समार्यामि वेरमणि मुसावारा वेरमणि शिखा पदं वेरमणि सुरामेरय मध्यपमादत्ताना वेरमणि सिद्धा समादियामि समारयामि सुराया मध्यपमादत्ता वेरमणि सिद्धा पदम् समा चरत भि चारिकं बहुजन बहुजनहिताय बहुजन सुखाय लोकानुकम्पाय अत्थाय हिताय सुखाय देशेत देशेथ धम्मं आदि कल्याणं मध्ये कल्याणं पर्योसानकल्याणम् साथम् संव्यञ्जनम् केवल परिपुणम् परिशुद्धम् ब्रह्मचर्यम् पकासेथ सपपापस्य अकरणम् कुशलस्य उपसम्पदा सचित्पर्योदपनम् एतम् बुद्धानशासनम् धम्मं चरे सुचरितम् नतम् दुच्चरितं चरे धम्मचारी सुखं सेति अस्मिन् लोके परम् च न तावता यावता बहुभाषति यो च अम्पम्पि श्रुत्वा न धर्मम् कार्येण पश्यति